अभिवादे अहमस्मि नीतीश भारद्वाजः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ मुख्यवार्ताः। इटली देशं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः G7 इति शिखरसम्मेलने भव्यं स्वागतं समाचरितम्। प्रधानमन्त्री तत्र ग्लोबल साउथ इति अथ विकास जलवायु परिवर्तन सन्निवेशु प्रकरणेषु स्वीयं मन्तव्यं प्रस्तोष्यति। कुवैत अग्निकाण्डे मृतानां 45 भारतीयानां पार्थिवशरीराणि स्वीकृत्य आनयति विशेषविमानम्। विदेश राज्यमन्त्री कीर्तिवर्धन सिंह अपि विमाने उपस्थितः। मृतकेषु अधिकाः केरलनिवासिनः सन्ति। मदिरानीति भ्रष्टाचार प्रकरणे आरोपिणः अरविन्द केजरीवालस्य मुक्तियाचिकायाम् अद्य विशिष्टन्यायालये भवेत् वादश्रवणम्। तत्रैव स्वाति मालीवालस्य प्रकरणे विभव कुमारस्य मुक्तियाचिकायामपि अद्य उच्चन्यायालये भवेत् निर्णयः। जम्मूकश्मीरे सर्वेषु विद्यालयेषु राष्ट्रगानम् अनिवार्यम् अभवत्। छात्रेषु एकतायाः अनुशासनस्य च भावनाम् उत्पादयितुं मुख्योद्देश्यः। बिहारस्य बक्सर जनपदे सर्वाधिकं 47 समङ्कितं तापमानम्। हिमाचलस्य अनेकेषु भागेषु अपि तापमानं 5-6 डिग्री मितम् अधिकम् अभवत्। दिल्ली, पंजाब, हरियाणा, राजस्थान, झारखंड राज्येषु अपि उष्णतायाः प्रकोपः। 18 दिनाङ्कतः वृष्टेः पूर्वानुमानम्। अपि च 20-20 विश्वचषक क्रीडायां बांग्लादेशेन नीदरलैंड्स् दलं 25 धावनाङ्कैः पराभूतम्। अष्टशीर्षक्रमिके प्रवेशस्य सम्भावना नियता। तत्रैव इंग्लैंड दलेन केवलं 19 कन्दुकक्षेपेषु एव लक्ष्यं समर्ज्य ओमान दलम् 8 क्रीडकानां हानिपुरस्सरं पराजितम्। अथ वार्ताः विस्तृतीकृताः। G7 इति शिखरसम्मेलने सहभागितां समाचरितुम् इटलीदेशं प्राप्तस्य प्रधानमन्त्रिणः नरेन्द्रमोदिनः भव्यं स्वागतं समाचरितम्। तावत् प्रधानमन्त्री तत्र ग्लोबल साउथ इति अथ विकास जलवायु परिवर्तन सन्निवेशु प्रकरणेषु स्वीयं मन्तव्यं प्रस्तोष्यति। ध्येयं यत् G7 इति देशैः समं भारतस्य सुदृढाः सम्बन्धाः सन्ति। गत 5 वर्षतः भारतं प्रतिवर्षम् एतस्मिन् शिखरसम्मेलने सहभागितां समाचरति। भवद्भिः ज्ञेयं यत् G7 इति जगतः 7 सुदृढविकसितदेशानां समूहः अस्ति, यस्य सदस्येषु कनाडा, फ्रांस, जर्मनी, जापान, ब्रिटेन, संयुक्तराज्य अमेरिका देशाः सम्मिलिताः सन्ति। तावत् प्रधानमन्त्री मोदी तत्र इटली देशे G7 इति शिखरसम्मेलनात् पृथक् अनेकेषां देशानां नेतृभिः समं द्विपक्षीयोपवेशनानि अपि समाचरिष्यति। G7 इति शिखरसम्मेलने सहभागितां कर्तुम् इटलीदेशं प्राप्तः प्रधानमन्त्री नरेन्द्रमोदी सामाजिके सञ्जालपटले X इत्यत्र लिखितवान् यत् G7 इति शिखरसम्मेलने सहभागितार्थम् अहम् इटलीदेशं प्राप्तवान्। वैश्विकनेतृभिः समं सार्थकचर्चायां सम्मेलितुं समुत्सुकः अस्मि। अस्माकं लक्ष्यं सम्मिल्य वैश्विकसमाह्वानानां समाधानम् अथ उज्ज्वलभविष्यार्थम् अन्ताराष्ट्रियसहयोगसमेधनमस्ति। तावत् इटलीदेशे G7 इति शिखरसम्मेलनस्य गतदिने समारम्भः सञ्जातः। इटलीदेशस्य पुगलियास्थले आयोज्यमानस्य एतस्य शिखरसम्मेलनस्य प्रथमे दिने राउण्ड् टेबल् इति समूहविशेषसम्मेलनं समायोजितं गतम्। अत्रान्तरे इटलीदेशस्य प्रधानमन्त्री पदासीना जियोर्जिया मेलोनी इत्येषा उक्तवती यत् एतस्य शिखरसम्मेलनस्य उद्देश्यम् ऐक्यस्थापनं सम्मिल्य कार्याचरणमस्ति। अथ G7 इति सदस्यदेशाः सम्मिल्य एव अग्रे सरिष्यन्ति, उत्कर्षतां च प्राप्स्यन्ति। कुवैत देशे स्थितः भारतीय दूतावासः सूचितवान् यत् कुवैत देशे दुरापन्नायाम् अग्निकाण्ड दुर्घटनायां मृत्युं गतानां भारतीयानां पार्थिवं शरीरम् आदाय वायुसेनायाः एकं विशिष्टं विमानं कोच्चिस्थलं प्राप्तुम् इतः सम्प्रेषितं गतम्। ध्येयं यत् दक्षिणवर्ती कुवैत देशस्य मंगफ नगरे बुधवासरे षट्तलीये भवने प्रचण्डाग्निकाण्डं दुरापन्नमासीत्।
यत्र निधनं गतानां 45 भारतीयानां पार्थिवशरीराणि एतस्मिन् विशिष्टे विमाने स्थापितानि सन्ति। अत्र एतत् अवधेयं यत् विदेशराज्यमन्त्रिणा कीर्तिवर्धनसिंहेन कुवैतदेशीय अधिकारिभिः समं समन्वयं संस्थाप्य तत्र मृतानां भारतीयानां पार्थिवशरीरं स्वदेशं समानेतुं यथावश्यकं कार्यं समाचरितम्। तावत् विदेशराज्यमन्त्री कीर्तिवर्धनसिंहः स्वयमपि तेनैव विमानेन स्वदेशं समायाति। मदिरानीति भ्रष्टाचार प्रकरणे आरोपिणः अरविन्द केजरीवालस्य मुक्तियाचिकायाम् अवलम्ब्य अद्य विशिष्टन्यायालये वादश्रवणं समाचरेत्। तत्रैव स्वाति मालीवालस्य प्रकरणे विभुकुमारस्य मुक्तियाचिकायामपि अद्य उच्चन्यायालये निर्णयः भविष्यति। जम्मूकश्मीरस्य विद्यालयीय शिक्षा विभागेन केन्द्रशासितप्रदेशस्य सर्वेषु विद्यालयेषु प्रातःकालीनसभायाः समारम्भं राष्ट्रगानेन समं समाचरितुं निर्देशः प्रदत्तः अस्ति। पदक्रमस्य एतस्य उद्देश्यं छात्रेषु एकतायाः अनुशासनस्य च भावनायाः उत्पादनमस्ति। दिल्ल्यां जलसङ्कटप्रकरणमालक्ष्य शीर्षन्यायालये याचिकायाः निस्तारणाय न्यायालयेन उक्तं यत् न्यायालयस्य अस्मिन् विषये नीतिनिर्णयस्य विशेषज्ञता नास्ति। शीर्षन्यायालयेन उक्तं यत् राज्येषु यमुनानद्याः जलस्य वितरणं संवेदनशीलविषयः अस्ति। तत्रैव दिल्ल्यां जलसङ्कटप्रकरणे हिमाचलप्रदेशस्य पार्श्वे जलाशये जलस्य उपलब्धता नास्ति, अतः अतिरिक्तजलं दिल्लीनगराय न कल्पितुं शक्यते इति। राजनाथसिंहः द्वितीयवारं रक्षामन्त्रिपदस्य कार्यभारं निभालयति। राजनाथसिंहः अवदत् यत् वयं सशक्तस्य आत्मनिर्भरभारतस्य निर्माणं प्रति अग्रेसरन्तः स्मः। भारतं रक्षोत्पादने आत्मनिर्भरं निर्माय आगामिषु 5 वर्षेषु 50,000 कोटिरूप्यकाणि यावत् निर्यातस्य लक्ष्ये कार्यं विधीयमानमस्ति। दोबारा प्रधानमंत्री जी ने यह जिम्मेदारी रक्षा मंत्रालय की दी है। मैं समझता हूं कि जो हमारे पहले प्रायोरिटीज़ थी वही आगे भी हमारी प्रायोरिटीज़ रहेंगी और भारत की अभेद्य सुरक्षा और साथ ही साथ भारत की अजेय सेना और हमारे सैनिकों का कल्याण, ये हमारी प्रायोरिटीज़ में विशेष रूप से शामिल है। यानी हम चाहते हैं एक सशक्त भारत का निर्माण हो, आत्मनिर्भर भारत का निर्माण हो, ये हमारा उद्देश्य है। और साथ ही साथ रक्षा उत्पाद में हम आत्मनिर्भर बने, ये सबसे बड़ा उद्देश्य हमारा है। जी किशन रेड्डी इत्यसौ केन्द्रीयमन्त्रिणः प्रह्लाद जोशिनः उपस्थितौ केन्द्रीयकृष्णाङ्गार खदानमन्त्रीरूपेण कार्यभारं स्वीकृतवान्। सः सिकन्दराबादतः भारतीयजनतापार्टी इति दलस्य सांसदः अस्ति। तेलङ्गानाराज्यस्य सांसदः अथ भाजपदलस्य तेलङ्गाना एकांशस्य पूर्वाध्यक्षः बन्दी सञ्जयकुमारः गृहराज्यमन्त्रीरूपेण गृहमन्त्रालये कार्यभारं स्वीकृतवान्। पदभारसम्भालनात् पूर्वं सः स्वीये कार्यालये पूजार्चनमपि विहितवान्। किञ्जरापु राममोहन नायडुः नागरिकोड्डयनमन्त्रित्वेन प्रभारग्रहणं कृतवान्। सः पदभारं स्वीकृत्य एव तेन उक्तं यत् वयम् आगामि 100 दिवसानां कार्ययोजनां निर्मास्यामः इति। वयं वायवीययातायातम् अधिकं सुगमं करिष्यामः, सहैव नगराणां विमानयात्रया संयोजनमपि अस्माकं प्राथमिकता भविष्यति। पेमा खांडुः अरुणाचलप्रदेशस्य मुख्यमन्त्रीरूपेण शपथं स्वीकृतवान्। पेमा खांडुः तृतीयवारं राज्यस्य कार्यभारं स्वीकृतवान् अस्ति। शपथग्रहणसमारोहः राजधान्याः ईटानगरे सम्पन्नः। एतस्मिन् अवसरे केन्द्रीयगृहमन्त्री अमित शाहः, भाजपादलस्य राष्ट्रीयाध्यक्षः, केन्द्रीयस्वास्थ्यमन्त्री JP नड्डा अपि उपस्थितः आसीत्। निदाघलहरी कारणात् उत्तरभारते जनसमस्याः इतोपि समेधिताः।
उष्णतापमानं प्रतिदिनं नवं स्तरं प्राप्नोति। तावत् बिहारराज्यस्य बक्सर जनपदे गतदिवसे सर्वाधिकं 47.2 सेल्सियस् इति परिमितं तापमानं समङ्कितं गतम्। तत्रैव पञ्जाब प्रान्तस्य भटिण्डानगरं 47 डिग्री सेल्सियस् परिमितेन तापमानेन सममेव देशस्य द्वितीयं सर्वाधिकम् उष्णस्थानम् अवर्तत। तावत् उत्तरप्रदेशस्य कानपुरं, हरियाणायाः रोहतकस्थलं, राजस्थानस्य गङ्गानगरं, झारखण्डस्य डाल्टनगंज स्थलानि अपि उष्णप्रकोपपीडितानि आसन्। अत्रान्तरे ऋतुविज्ञानविभागेन 4 दिनानन्तरं प्रावृषः समारम्भस्य सम्भावना प्रकटिता अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।